स्यात् सर्वभूतानि इति निषेधः वर्तते। अत्र विचारः कस्यापि नास्ति। इदं वाक्यं निषेधवाक्यम्। अयं निषेधः अनारभ्याधीत निषेधः। कस्मिंश्चित् अपि क्रतुप्रकरणे इदं निषेधवाक्यं नास्ति। न हिं स्यात् सर्वभूतानि इति अयं निषेधः पुरुषार्थः। नाम यदि हिंसा क्रियते तर्हि पुरुषस्य पापं भवति। पुरुषार्थतया हिंसा न कर्तव्या। हिंसाकरणं पुरुषस्य दोषाय भवति, अनर्थाय भवति इति तेन न हिं स्यात् सर्वभूतानि इति वाक्येन पुरुषार्था एव हिंसा प्रतिषेधव्या। कृत्वर्थ निषेधो हि निषेधे हि सोपि कृत्वर्थ स्यात्। यदि कृत्वर्थ हिंसापि निषिध्यते, कृत्वर्थ हिंसापि यदि निषिध्यते तर्हि प्रतिषेधः कृत्वर्थ स्यात्। पश्यन्तु, कृत्वर्था या हिंसा सा हिंसा यदि निषिध्यते इति अर्थः। कृत्वर्थ निषेधे हि इत्यस्य कृत्वर्थः यः निषेधः इति वा अर्थः। उभयथापि अर्थः कर्तुं शक्यते। कृत्वर्थ निषेधे नाम हिंसा कृत्वर्थ निषिध्यते इति अर्थः, अथवा हिंसायाः निषेधः कृत्वर्थः इति वा भवतु। फलितोऽर्थः कः? यदि हिंसा क्रियते, कृत्वर्थं हिंसा क्रियते, तत् युक्तं नास्ति। कृत्वर्थं हिंसा न कर्तव्या इति अर्थः। तर्हि किम् आयाति? न हिं स्यात् सर्वभूतानि इति वाक्यमस्ति। इदं वाक्यम् अस्माभिः पुरुषार्थतया हिंसा निषेधं करोति इत्युच्यते। इदं वाक्यं कृत्वर्थ हिंसां निषेधति इति चेत् तर्हि किम् आयाति? कृत्वर्थं हिंसा न कर्तव्या। हिंसा क्रियते चेत् क्रतुः विफला भवति इत्यर्थः। प्रश्नः कः? न हिं स्यात् सर्वभूतानि इति वाक्यं कृत्वर्थ हिंसा प्रतिषेध वाक्यं वा पुरुषार्थ हिंसा प्रतिषेध वाक्यं वा? सः वदति पूर्वपक्षी पुरुषार्थ हिंसा प्रतिषेध वाक्यमेव। अविशेषे तु अयं प्रतिषेधः कृत्वर्थोऽपि भवति पुरुषार्थोऽपि भवति इति यदि उच्यते तर्हि प्रतिषेधविधिर्नाम प्रतिषेधोऽपि विधिरेव। विधिः प्रतिषेधः इति द्वैविध्यम् अस्माभिः चिन्त्यते किल। वस्तुतः विधिः प्रतिषेधश्च इति द्वैविध्यं नास्ति। प्रतिषेधोऽपि एकविधः विधिरेव। तर्हि किम् आयाति? अयं प्रतिषेधविधि न हिं स्यात् सर्वभूतानि इति सः कृत्वर्थः भवति, पुरुषार्थः भवति, पुरुषार्थश्च भवति इत्युक्तौ तर्हि किं भवति? एकस्यैव प्रतिषेधविधेः कृत्वर्थत्वं पुरुषार्थत्वम् इति वैरूप्यं भवति। नाम एकमेव वाक्यं पुरुषार्थ हिंसा निषेधकं कृत्वर्थ हिंसा निषेधकम् इत्युक्तौ वैरूप्यं भवति। तस्मात् पुरुषार्थानामेव हिंसानाम् इह प्रतिषेधः, न कृत्वर्थानां हिंसानाम् इति तत्र पूर्वपक्षी मन्यते। तदिदं बालसम्मोहनम् एवं न वक्तव्यं। किम् अविशेषेण प्रवृत्तौ वैरूप्यं भवति इति भवता उक्तं। किं वैरूप्यं? सामान्यतः सर्वत्र प्रवृत्तं वर्तते। कृत्वर्थ प्रतिषेधः भवति चेत् पुरुषार्थ प्रतिषेधः न भवति, पुरुषार्थ प्रतिषेधः भवति चेत् कृत्वर्थ प्रतिषेधः न भवति इति तु वक्तुं न शक्यते। यदि कृत्वर्थ हिंसाम् उद्दिश्य
प्रतिषेधः क्रियते। पुरुषार्थ हिंसाम् उद्दिश्य प्रतिषेधः यदि क्रियेत, प्रतिषेधः क्रियेत तदा वैरूप्यं स्यात्, तदा वैरूप्यं स्यात्। कृत्वर्थ हिंसा प्रतिषेधव्या न कर्तव्या, पुरुषार्थ हिंसा न कर्तव्या इति अर्थवर्णनं यदि कुर्मः तदानीं किं भवति, तदानीं किं भवति, वैरूप्यं भवति, तदानीं वैरूप्यं भवति। परन्तु तथा नास्ति, तथा नास्ति। तत्र किं भवति अत्र, परन्तु तथा नास्ति। अत्र अविशेषेण उच्यते चेत् वैरूप्यं भवति, अन्यथा न भवति इति कथम् आचार्य? तत्र अविशेषेण उच्यते चेत् वैरूप्यम् इति पूर्वपक्षिणा उक्तं। तस्य आशयः एकः प्रतिषेधः कृत्वर्थ हिंसा विषयकः पुरुषार्थ हिंसा विषयकश्च इत्युक्तौ वैरूप्यं। सिद्धान्ती वदति मया कृत्वर्थ हिंसा न कर्तव्या, पुरुषार्थ हिंसा न कर्तव्या इति एकं निषेधम् उभयार्थतया यदि वयं वदामः तदानीं वैरूप्यं भवति। नाम एक एव निषेधः उभयार्थः भवति चेत् वैरूप्यम् उद्देश्यद्वयं भवति इति। परन्तु वयं तथा न वदामः। किन्तु किं वदामः, हिंसा सामान्यम् उद्दिश्य प्रतिषेधं कुर्मः। का अनुभूतिः? हिंसा सामान्यम् उद्दिश्य प्रतिषेध्य उपस्थापित क्रतु पुरुष गोचरत्वात् प्रतिषेधस्य प्रतिषेध्या हिंसा, प्रतिषेध्या हिंसा तदुपस्थापित हिंसा इत्युक्तौ सा चिन्तयति कृत्वर्थमपि हिंसा भवति, पुरुषार्थमपि हिंसा भवति। तत्र प्रतिषेध्याया हिंसा तदुपस्थापित क्रतु पुरुष गोचरत्वात् प्रतिषेधस्य अयं प्रतिषेधः क्रतु पुरुष उभय गोचरः भवति। यदा तु हिंसा मात्रम् उद्दिश्य प्रतिषेधः क्रियते तदा अस्य किं वैरूप्यं? तत्र वदति हिंसा मात्रम् उद्दिश्य प्रतिषेधः यदि क्रियते वैरूप्यं किम् अस्ति? हिंसा सामान्यम् उद्दिश्य प्रतिषेधः क्रियते, हिंसा न कर्तव्या इति। तदानीं वैरूप्यं नास्ति। तद्यथा या भोजनार्थं मांसोत्पादने हिंसा, तत्र हिंसा पुरुषार्थ विषयेपि द्विधा वर्तते। भोजनार्थं मांसम् उत्पादनीयं, तदर्थं हिंसा। अन्या हिंसा वर्तते वैरि निर्यातनार्थतया साक्षात् पुरुषार्थ। उभयथापि साक्षात् पुरुषार्थत्वं वर्तते। तत्र अविशेषेणापि प्रतिषेधः प्रवर्तते। अविशेषेणापि प्रतिषिध्यमानायापि हिंसायां नास्ति वैरूप्यं। पुरुषार्थ हिंसा विषये एव एवम् उच्यते, पुरुषार्थ हिंसा न कर्तव्या इत्युच्यते। ततः कश्चन पृच्छति, हे मांसार्थ हिंसा वैरि निर्यातनार्थं वैरि नाशार्थं हिंसाद्वयम् उद्दिश्य प्रतिषेधः क्रियते चेत् वैरूप्यम् इति उच्यते वा? न उच्यते। तद्वत् पुरुषार्थ हिंसा वा भवतु, अन्या हिंसा भवति कृत्वर्थ हिंसा, पुरुषार्थ हिंसा वा भवतु कृत्वर्थ हिंसा वा भवतु, हिंसा सामान्यम् उद्दिश्य प्रतिषेधः क्रियते। इतरथा तत्रापि भोजनांगता पुरुषार्थता च प्रतिषेधस्य स्यात् इति वैरूप्यं स्यात्। भोजनांगता पुरुषार्थता च प्रतिषेधस्य स्यात्। एकः प्रतिषेधः भोजनांगं भोजन विषयकम् इत्यर्थः, विषयकः इत्यर्थः। अपरः प्रतिषेधः साक्षात् पुरुषार्थः, वैरिमरणरूपां हिंसाम् उद्दिश्य यत्र प्रतिषेधः क्रियते तत्र साक्षात् पुरुषार्थत्वं प्रतिषेधस्य भवति इति। तत्रापि भोजनांगता पुरुषार्थता च प्रतिषेधस्य स्यादिति वैरूप्यं स्यात्। तस्मात् यैव काचित् येन केनापि प्रकारेण प्रसक्ता हिंसा सा सर्वा सामान्येन प्रतिषिध्यते। यैव काचित् येन केनापि प्रकारेण प्रसक्ता हिंसा सा सर्वा सामान्येन प्रतिषिध्यते। पुरुषार्थश्च प्रतिषेधः अनारभ्यादि
अयं प्रतिषेधः सर्व हिंसा विषयकः, हिंसा सामान्य विषयकः। या हिंसा प्रसक्ता तां सर्वां हिंसां निषेधति इदं वाक्यं। पुरुषार्थश्च प्रतिषेधः अनारभ्यातीतत्वात्। कर्तुप्रकरणे इदं वाक्यं नास्ति, कर्तुप्रकरणे इदं वाक्यं नास्ति, अतः अयं प्रतिषेधः पुरुषार्थः भवति। तस्मात् अग्निशोमीय हिंसापि असति विधेयत्वे प्रतिषेधगोचरस्य। तत्र पुरुषार्थश्च प्रतिषेधः इति वाक्यस्य को अर्थः आचार्य? वदामि। एतावत्पर्यन्तं किम् उक्तम्? अयं प्रतिषेधः कर्तृत्वोऽपि भवति पुरुषार्थोऽपि भवति। हिंसा सामान्यं प्रतिषेधति इदं वाक्यम् इति उक्तम्। इदानीं वदति पुरुषार्थः इति पक्षः स्वीक्रियताम्। भवतां पक्षः पुरुषार्थः प्रतिषेधः इति पक्षः। तत्पक्षेपि पुरुषार्थश्च प्रतिषेधः अनारभ्याधीतत्वात्। अयं प्रतिषेधः पुरुषार्थः इति स्वीक्रियताम्। पुरुषार्थश्च प्रतिषेधः अनारभ्याधीतत्वात् अयं प्रतिषेधः पुरुषार्थः भवति इति स्वीक्रियताम्। कर्तृर्थः इति मास्तु इति भवत्पक्षे स्थित्वापि उच्यते अनारभ्याधीतत्वात्। तर्हि प्रश्नः, अग्निशोमीय हिंसा वर्तते किल, अग्निशोमीय हिंसा विधेया वा न वा? प्रश्नं करोति। अग्निशोमीय हिंसा विधेया वा न वा? विधेय नाम विहितक्रतुर्वा न वा? विहितक्रतुः न भवति चेत् प्रतिषेधगोचरः भवति। अग्निशोमीय हिंसा वर्तते। इयम् अग्निशोमीय हिंसा यदि न विधीयते, वस्तुतः विधीयते, न विधीयते इति मन्यताम्, न विधीयते। भवता किम् उक्तम्? पुरुषार्थः निषेधः इत्युक्तम्। तत्र अग्निशोमीय हिंसा पुरुषार्थः भवति इति मन्यताम्, पुरुषार्थः इति मन्यताम्। तर्हि न विधेया इति आगच्छति, न विधेया। तर्हि अग्निशोमीय हिंसा न कर्तव्या इति भवति। असति विधेयत्वे प्रतिषेधगोचरः स्यात्। अग्निशोमीय हिंसा विधेया वा न वा? एवं स्वीकुर्वन्तु। अग्निशोमीय हिंसा विधेया वा न वा? यदि अग्निशोमीय हिंसा न विधेया पुरुषार्थ हिंसा सामान्यं निषिद्धं किल, पुरुषार्थ हिंसा सामान्यं निषिद्धं। तर्हि अग्निशोमीय हिंसा न कर्तव्या। यदि विधेय तर्हि किं भवति? अग्निशोमीय वाक्यं विशेषविषयकं सामान्य विषयः यः निषेधः विरोधादि हिंसान्तराणि अवलम्बते। अत्र इदानीं प्रश्नः भवति, प्रतिषेधः अनारभ्याधीतः, अयं प्रतिषेधः अनारभ्याधीतः वर्तते। इदं तु सिद्धान्ते यद्यपि हिंसा सामान्यम् अत्र निषिध्यते। मया पुनः उच्यते अस्य वाक्यस्य अर्थः, पुरुषार्थश्च प्रतिषेधः अनारभ्याधीतत्वात् वाक्यमस्ति किल, तस्य अर्थवर्णनं पुनः क्रियते मया। कथं क्रियते इति चेत्, भोः न हिंस्यात् सर्वा भूतानि इति वाक्यम् अनारभ्याधीतवाक्यं क्रतुप्रकरणे नास्ति। अतः इदं वाक्यं निषेधं बोधयति। कस्य निषेधं बोधयति? हिंसा सामान्यस्य निषेधं बोधयति। यदि भवान् हिंसा सामान्यात् निवर्तते, तर्हि किं भवति? पुरुषस्य भवतः किञ्चित् अभ्युदयः भवति, तावदेव। तदेव वदति पुरुषार्थश्च प्रतिषेधः अनारभ्याधीतत्वात्। मया किम् उक्तं? पूर्वपक्षम् अभ्युपगम्य इदम् उक्तम् इति मया पूर्वमुक्तं। तथा अर्थः नास्ति। तत्र हिंसा कृत्वर्थो वा, हिंसा कृत्वर्था निषिध्यते वा, पुरुषार्थ हिंसा निषिध्यते वा इति विचारः एकत्र भवतु। प्रतिषेधस्तु पुरुषार्थ एव, प्रतिषेधस्तु पुरुषार्थ एव।
या कापि हिंसा क्रियतां कृत्वर्थं वा मार्थं वा वैर्निर्यातनात् इत्येव अर्थः स्वीकर्तव्यः। तर्हि किम् आयाति तस्मात् अग्निशोमीय हिंसापि असति विधेयत्वे प्रतिषेधगोचरः स्यात्। अग्निशोमीय हिंसा वर्तते, इयं हिंसा विधेया नास्ति, निषेधस्तु अनारभ्याधीतः। अनारभ्याधीतत्वात् अयं निषेधः विधेयेपि गच्छति अविधेयेपि गच्छति। अनारभ्याधीतत्वात् अयं निषेधः अविधेय हिंसा विषयेपि भवति। अग्निशोमीय हिंसा विधेया इत्युच्यताम्। तर्हि किं कर्तव्यं? तदानीं क्लेशः भवति। अग्निशोमीय हिंसा विधीयते, निषेधस्तु हिंसा सामान्य विषयकः। किम् आयाति? यदि भवान् यां काञ्चित् हिंसाम् अनुतिष्ठति तर्हि पापं भवति इति निषेधवाक्यस्य अर्थः। अग्निशोमीय हिंसा कर्तव्या इति शास्त्रं बोधयति। योदीक्षितः यदग्निशोमीयं क्वचम् आलभते इति अग्निशोमीय हिंसा कर्तव्या इति शास्त्रं बोधयति। अग्निशोमीय हिंसा अनुष्ठातव्या वा न वा? प्रतिषेधस्तु पुरुषार्थः। प्रतिषेधस्तु पुरुषार्थः। हिंसा यदि अनुष्ठीयते या अनुष्ठीयते पापं भवति इति बोधयति। अग्निशोमीय हिंसा न विधेया चेत् चिन्ता नास्ति, तस्य कर्तव्यत्वमेव नास्ति। यदि विधेया तर्हि, यदि अग्निशोमीय हिंसा विधेया तर्हि शास्त्रं विदधाति अनुष्ठातव्यं। हिंसा सामान्यं प्रतिषिध्यते तर्हि किं कर्तव्यम् इति चेत् इदं तु विशेषशास्त्रं। सामान्य विषयकः निषेधः। अयं हिंसा सामान्य विषयकः निषेधः, हिंसा विशेष विषयक विधि अनयोर्विरोधः वर्तते। या कापि हिंसा न कर्तव्या इत्युक्तौ अग्निशोमीय हिंसापि न कर्तव्या एव। परन्तु शास्त्रम् अग्निशोमीय हिंसां विदधाति। किं कुर्मः इति चेत् हिंसान्तराणि अवलम्बते। शास्त्रस्य रक्षणं कर्तव्यम्। एतद् हिंसां विहाय अन्या हिंसा न कर्तव्या इति तत्र सांख्याः वदन्ति। अत्र आरम्भे एव एवमेव उक्तं खलु, पुरुषार्थ इत्येव उक्तं निषेधः, पुनः तदेव अत्र तद् अत्र को भेदः? न तत्र आरम्भे पुरुषार्थः इति आरब्धं किल, तत् सिद्धान्तवाक्यं। सिद्धान्ते वा पूर्वपक्षी वा अनारभ्याधीतत्वात् पुरुषार्थः इति विषये न विप्रतिपद्यते। उभयोः तदेव मतं। परन्तु पूर्वपक्षी किम् उक्तवान्? अस्य निषेधस्य पुरुषार्थत्वेपि निषेध विषयः पुरुषार्थः इत्युक्तवान्। निषेध विषयः हिंसा पुरुषार्थ हिंसा इव इति पूर्वपक्षः। सिद्धान्तस्तु निषेध विषय हिंसा तत्र पुरुषार्थो वा पुरुषार्थ हिंसा वा कृत्वर्थ हिंसा वा भवतु, हिंसा सामान्यम् इति सिद्धान्ती वदति। तत्र निषेध पुरुषार्थ इत्यत्र अनयोः भेदः नास्ति। पूर्वपक्षी सिद्धान्तिनोः अवगतं वा? अत्र सांख्याः वदन्ति अग्निशोमीय हिंसा विधेया भवतु, परन्तु अयं विधिः कृत्वर्थः। हिंसा विधिः, अग्निशोमीय हिंसा विधिः कृत्वर्थः भवति। कृत्वर्थः नाम कृत्वर्थः अयं विधिः। प्रतिषेधस्तु पुरुषार्थः, तर्हि विधेयभेदेन अविरोधात् न बाधः। विधेयभेदः वर्तते। पश्यन्तु, प्रतिषेधस्तु पुरुषार्थः, कृत्वर्थस्तु विधि। नाम अग्निशोमीय हिंसा क्रियते चेत् को लाभः? ज्योतिष्ठोमयागः पुष्कलः भवति। ज्योतिष्ठोमयागस्य पौष्कल्यं भवति। अवगतं वा? ज्योतिष्ठोमयागस्य पुष्कलत्वं भवति। हिंसा न कर्तव्या इति प्रतिषेधः वर्तते। यदि हिंसा क्रियते तर्हि का अनुपत्तिः? पुरुषस्य पापं भवति। अवगतं वा? तत्र विषयभेदेन अविरोधः न बाधः। आचार्य, अविरोधः कथम् आचार्य?
विधि कर्तर्थः निषेधस्तु पुरुषार्थः। पुरुषार्थः अत्रैव पर्यवस्यते खलु आचार्य, या कापि हिंसा न कर्तव्या इति। न तत्र एवं भवति, कर्तर्थं भवता अग्निशोमी हिंसा क्रियते चेत् क्रतुः पुष्कलः भवति इति शास्त्रं वदति। भवता हिंसा क्रियते चेत् पापं भवति इति निषेधशास्त्रं वदति। को विरोधः? सा हिंसापि कृत्वर्थः हिंसापि न कर्तव्या इत्येव निषेधवाक्यं वदति खलु। भवतु पापं भवतु, तेन किं पापं भवति? तेन विरोधः आगतः। अग्निशोमी हिंसा क्रियते चेदपि पापं भवतु, इष्टापत्तिः पापमपि भवतु पौष्कल्यमपि भवतु। क्रतोः पौष्कल्यार्थम् अग्निशोमी हिंसा कर्तव्या। पापं तु भवत्येव। पापमपि भवति पौष्कल्यमपि सिद्ध्यति इति वा? एवम्। आलभति इति क्रिया पुरुषं प्रति एव इति न, तत्र उभयमपि भवति। अत्र पुरुषार्थः निषेधः इति नहीनं पापे सति पौष्कल्यं कथं भवति आचार्य? पापं तु पुरुषस्य भवति, क्रतुः पुष्कलः भवति। अवगम्यते वा? तथा वर्तते। तत्र इष्टिः भवति किल, दर्शपूर्णमास इष्टिः, दर्शपूर्णमास इष्टिः भवति। इष्टौ तत्र नमांसमश्नीयात् न स्त्रियमुपेयात् नानृतं वदे नमागुं समश्नीयात् न स्त्रियमुपेयात् नास्य पल्पूलनेन वासः पल्पूनैव एतद्धिते वा सर्वं न कुर्वन्ति इति वर्तते। तत्र इष्टि प्रकरणे अनृतवदनादिकं निषिद्धं वर्तते। यदि अयम् अनृतवदनं करोति तर्हि किं भवति? इष्टिः विगुणा भवति। इष्टिः विगुणा भवति, अस्ति विषये केऽपि न भवति। तत्र कर्तृर्थत्व पुरुषार्थत्व विवेकः कर्तव्यः। इदं तु साङ्ख्यमतम्। इतोपि सारतया वदामि वा? साङ्ख्याः वदन्ति पापं भवतु पुरुषस्य, क्रतुपौष्कल्यार्थं हिंसा कर्तव्या। तर्हि पापं भवति किल पुरुषस्य, तत्पाप निवर्हणार्थं तत्पाप निवर्हणार्थं तेन प्रायश्चित्तं कर्तव्यं। क्रतोः पौष्कल्यं भवति इति तेषां मतं। तदेव वदति क्रतोः हिंसा भवितव्यं, पुरुषस्य तु तद्वर्जनेन इति। तत्र क्रतुः हिंसारूपः भवति, पुरुषः तावत् हिंसावान् न भवति इति कथं भवितुमर्हति? अयं तु कर्तर्थं हिंसां करोति, कर्तर्थं हिंसां करोति पुरुषः कश्चन, सः हिंसां न करोति इति कथं वक्तुं शक्यते? नाम पुनः वदामि, कृत्यर्थं हिंसा कर्तव्या इति शास्त्रं वदति, पुरुषेण हिंसा न कर्तव्या इत्यपि प्रतिषेधशास्त्रं वदति। वयं कथं भवितुमर्हति? हिंसा न क्रियते चेत् कर्तुः न भवति, हिंसा न क्रियते चेत् क्रतुः पुष्कलः न भवति, हिंसा क्रियते चेत् पुरुषस्तु पापभाग् भवत्येव, उभयं तु न भवति इति साङ्ख्याः पृच्छन्ति। अवगतं वा? साङ्ख्यानां मते क्रतुहिंसायाः अपि हिंसात्वमेव, निषेधशास्त्रं क्रतुहिंसां विहाय अन्यहिंसामेव विषयीकरोति इति तु परमसिद्धान्तः मीमांसकानां। तं सिद्धान्तं साङ्ख्याः नाङ्गीकुर्वन्ति। इदं सत्यम्, अंगविधिमात्र आलोचनायां नास्ति विरोधः। अंगविधिमात्रं यदि आलोच्यते तदानीं विरोधः नास्ति। अंगविधिमात्र आलोचनायां विरोधो नास्ति, सत्यं। कथं चेत् पश्यन्तु, अग्निशोमीयं पशुमालभते इति विधिवाक्यमस्ति। इदम् अस्माभिः आलोच्यते, तदानीं विरोधः नास्ति। परन्तु ज्योतिष्टोम विधिः वर्तते। ज्योतिष्टोमेन स्वर्गकामो यजेत, सोमेन यजेत इति विधिवाक्यं। तद्विधिवाक्यं किं करोति? साङ्गं ज्योतिष्टोम प्रधानं पुरुषस्य विदधाति। इदं वाक्यं साङ्गज्योतिष्टोम यागं विदधाति वा?
तदानीं पुरुषार्थहिंसा निषेधम् अग्निशोमीय हिंसायाम् अवतरन्तं निर्णुद्धि। अत्र पश्यतु, ज्योतिष्ठोमयागः ज्योतिष्ठोमयागः कर्तव्यः इति विधिवाक्यं वर्तते। ज्योतिष्ठोमयागः कर्तव्यः इति यद् विधिवाक्यं सांगज्योतिष्ठोमयागं विदधाति, सांगज्योतिष्ठोमयागं विदधाति, तद्विधिवाक्यं तत्र यदा प्रवर्तते तदानीम् अयं पुरुषः अंगैः सहितं ज्योतिष्ठोमयागं अनुष्ठातुं यतते, उद्यतः भवति। तदानीं ज्योतिष्ठोमयागस्य अंगभूत अग्निशोमीय हिंसां कर्तुं सः यदा प्रवर्तते तदानीं न हिंस्यात् सर्वाभूतानि इति निषेधवाक्यं तं निर्णुद्धि। पश्यन्तु कुत्र विरोधः इति पश्यन्तु। तत्र पुरुषार्थः अयं निषेधः हिंसा सामान्य विषयकः निषेधः। अयं ज्योतिष्ठोमयागं सांगं कर्तुं यदा प्रयतते तदानीम् अग्निशोमे हिंसामपि कर्तुं सः सिद्धः। तदा अग्निशोमे हिंसा न कर्तव्या इति अनेन शास्त्रेण बाध्यते। तर्हि अग्निशोमे हिंसापि प्रतिषिध्येत। कदा प्रतिषिध्येत? विधौ तु अप्रवर्तके सति अयं विधिः, अग्निशोमीय विधिः यदि अप्रवर्तकः तूष्णीं तिष्ठति तदानीं न हिंस्या इति वाक्यं सर्वत्र प्रचलति किल, अग्निशोमीय हिंसामपि तत्र प्रतिषेधति। इदं पूर्वोक्तरीत्या विरोधः नास्ति खलु आचार्य? पुरुषस्य पापं भवति, अस्य तु पौष्कल्यं सिद्ध्यति क्रतोः। वदामि, तत्र सर्वं वदति भोः, तत्र उभयोरपि विरोधः अस्ति इति सिद्धान्ति वदति। पुरुषस्य पापं भवति किञ्चित्, कृत्वर्थं हिंसा कर्तव्या, अतः हिंसया कृत्वानुष्ठानं पूरयतु। पुरुषस्य पापं जातम् इति अस्ति किल, तदर्थं प्रायश्चित्तं कुर्यात् इति सांख्यमतम्। सिद्धान्ति वदति, शृण्वन्तु, सिद्धान्ति वदति तत्र कुत्र विरोधः इति स्पष्टयति, कुत्र विरोधः इति स्पष्टयति। तत्र सत्यम् इत्युक्तवान्। वस्तुतः अग्निशोमीय विधिः कश्चन वर्तते, न हिंस्यादिति प्रतिषेधः कश्चन वर्तते। अनयोर्विरोधः कोऽपि नास्ति, अनयोर्विरोधः कोऽपि नास्ति। यतः अग्निशोमीयं पशुमालभयत इति अंगविधिः तस्य न हिंसा इति वाक्यस्य च विरोधः एव वक्तुं न शक्यते। कुतः? न हिंसा सामान्यं निषिध्यते अनेन वाक्येन, हिंसा सामान्यं निषिध्यते अनेन वाक्येन। अंगम् अनुष्ठीयते चेत् किञ्चित् पापं भवतु, परन्तु अंगत्वादेव पापं शक्यते। अंगं विना क्रतुः पूर्णः न भवति। अतः अंगानुष्ठानं कर्तव्यं, किञ्चित् पापं भवति चेत् भवतु इति यः मन्यते स एव कार्यं करोति। परन्तु तत्र अन्यत्र नीतम् अस्ति। तत्र विषयः कः इति चेत् अंगस्य अनुष्ठानं क्रियते चेदेव प्रधानं पूर्णं भवति। तदर्थं कर्तव्यम् अंगं। तत्र पापं भवति चेत् पापं भवतु इति पूर्वमुक्तम्। इदानीं वदति एवम् उक्तं समीचीनं भवता। कदा? अग्निशोमीय हिंसा मात्रं पर्यालोचितं चेत् तथा भवति। तथा नास्ति। ज्योतिष्ठोम विधिः कश्चन वर्तते। ज्योतिष्ठोम विधिः अंगसहित ज्योतिष्ठोमं विदधाति। तत्र अंगं नाम अग्निशोमीय हिंसा। अग्निशोमीय हिंसां वर्जयित्वा ज्योतिष्ठोमः कर्तुं न शक्यते। ज्योतिष्ठोमः अग्निशोमीय हिंसां वर्जयित्वा ज्योतिष्ठोमः कर्तुं न शक्यते। तर्हि किम् आयाति? तर्हि विरोधः भवति। तत्र पुनः वदामि,
मध्ये अन्यत्र भवता नीतमस्ति तत्र अङ्गविधिमात्रं यः पर्यालोचयति तदानीं विरोधः नास्ति। यतः किं भवति, अग्निशोमीय हिंसा कर्तव्या, अग्निशोमीयः अङ्गं वर्तते, इदम् अङ्गं क्रियते चेदेव ज्योतिष्टोमः पुष्कलः भवति, अतः अङ्गानुष्ठानं करोति। भिन्नविषयिकत्वात् विरोधः इति पूर्वम् उक्तं तदेव। अहं पूरयामि एकक्षणं। तत्र शृण्वन्तु, अङ्गविधिमात्रं यदि पर्यालोच्यते तदानीं विरोधः न भवत्येव। यतः इदम् अङ्गं कर्तव्यम् इति वदति, तत्र पुरुषार्थः निषेधः वर्तते, समीचीनं। परन्तु तथा नास्ति। सोमेन यजेत इति वाक्यम् अस्ति। इदं वाक्यं साङ्गज्योतिष्टोमं विदधाति, साङ्गज्योतिष्टोमं कर्तव्यत्वेन विदधाति। तर्हि किम् आयाति, अत्र पुरुषार्थहिंसा निषेधः अत्र उच्यते। सम्यक् पश्यन्तु, भवता किम् उक्तं, कृत्वर्थहिंसा पुरुषार्थनिषेधः, अनयोर्विरोधः नास्ति इति साङ्ख्येन उक्तमस्ति। अयं सिद्धान्ती वदति उभयोपि पुरुषार्थमेव इति वदति। कथम् इति चेत् ज्योतिष्टोमः पुरुषार्थः किल, ज्योतिष्टोमार्थं किल हिंसा क्रियते, अग्निशोमीय हिंसा क्रियते। तर्हि किम् आयाति, अग्निशोमीय हिंसा अपि पुरुषार्थ हिंसा जाता, अग्निशोमीय हिंसा अपि पुरुषार्थ हिंसा जाता इति आशयः। आचार्य, हलो आचार्य, समापयामि भोः, भवान् मध्ये पृच्छति चेत् गच्छति। आचार्य, अयम् एकः अंशः नावगतः आचार्य। भवता अवगम्यते, अहं वदामि अनन्तरं भवान् पृच्छतु। सिद्धान्तं समापयामि, पृच्छतु। तत्र अङ्गविधिमात् पर्यालोचनायाम् अङ्गविधि पूर्वपक्षी किम् उक्तवान्, कृत्वर्थहिंसा, अग्निशोमीय हिंसा कृत्वर्थहिंसा, निषेधस्तावत् पुरुषार्थः। सारतया वक्तव्यं चेत् किञ्चित् पापं तस्य भवति चेत् भवतु, तेन तु हिंसा अनुष्ठातव्या, अनुष्ठीयते चेदेव ज्योतिष्टोमयागः पूर्णः भवति इति। तेन किं जातं, न हिंस्यात् सर्वाभूतानि इति वाक्यं, विहित हिंसा व्यतिरिक्त विषयकम् इति तेन स्वीकृतं। विहित हिंसा व्यतिरिक्त विषयकम् इति यत् सिद्धान्तिना स्वीकृतं तत् तेन न स्वीकृतम्। अग्निशोमीय हिंसा स्थलेपि पापं भवति इति पूर्वपक्षिणा स्वीकृतं। सिद्धान्ती वदति सत्यमिति अर्धाङ्गीकारं कृत्वा सः वदति सत्यं, तत्र अङ्गविधिमात्रं पर्यालोच्यते चेत्, नाम अग्निशोमीयं पशुमालभेत इति वाक्यं, पशुमालभते इति वाक्यम्, इदं वाक्यं ज्योतिष्टोमस्य अङ्गं विदधाति। एतन्मात्रं भवान् पर्यालोचयति चेत् भवदुक्तं समीचीनमेव। इयं हिंसा तावत् कृत्वङ्गतया भवति। हिंसा सामान्यस्य निषेधः पुरुषार्थः वर्तते। अतः तावत् तस्य तावत् किञ्चित् पापं भवत्येव इति भवदुक्तं। तत् कदाचित् समीचीनं भवेत्, परन्तु अस्माभिः तथा वर्णनं न क्रियते। सोमेन यजेत इति वाक्यं साङ्गज्योतिष्टोमविधायकं वाक्यं, तद्वाक्यं साङ्गज्योतिष्टोमविधायकं वाक्यं सोमेन यजेत इति वाक्यं, तद्वाक्यं साङ्गप्रधानं पुरुषस्य विदधाति। तर्हि साङ्गज्योतिष्टोमः कर्तव्यः। साङ्गज्योतिष्टोमः किमर्थं कर्तव्यः? पुरुषार्थतया कर्तव्यः। अग्निशोमीयस्य तु क्रतुः प्रयोजनं, साङ्गज्योतिष्टोमस्य क्रतुः न प्रयोजनं। साङ्गज्योतिष्टोमक्रतोः प्रयोजनं किं? स्वर्गः,
स्वर्गः अथवा नित्यत्वे पापक्षयः। एवञ्च सांगज्योतिष्टोमः कर्तव्यः इति यदा उक्तं तदानीं किं भवति? सांगज्योतिष्टोम अनुष्ठानं करोति, मध्ये हिंसापि भवति। तर्हि अयं सांगज्योतिष्टोमयागः तत्र हिंसा पापजनकः जातः। पुरुषार्थः निषेधः वर्तते, अनयोर्विरोधः वर्तते वा? तदेव वदति अग्निशोमी हिंसायाम् अवतरन्तं निरुणद्धि। पुरुषार्थः ज्योतिष्टोमयागः, सांगज्योतिष्टोमयागः, पुरुषार्थः निषेधः। सांगज्योतिष्टोमयागस्तु पुरुषार्थः, तन्मध्ये हिंसा वर्तते। हिंसायां यः अवतीर्णः पुरुषः तं पुरुषं न हिंस्याति वाक्यं निरुणद्धि। अरे तत्र पुरुष यदि भवान् हिंसां करोति पापं भवति इति वदति। अयं तावत् पुरुषार्थमेव यागम् अनुतिष्ठति। यागस्तु पुरुषार्थः किल, अङ्गान्येव कृत्वर्थानि, यागस्तु पुरुषार्थः किल। तर्हि अंगसहित यागं कर्तुम् अंगसहित यागः पुरुषार्थः, तं कर्तुम् अयं सिद्धः भूत्वा यदा अंगं हिंसाम् अनुतिष्ठति तदानीं तावत् निषेधः वर्तते। तदेव वदति, उपवादनं करोति अग्निशोमीय हिंसां वर्जयत ज्योतिष्टोमः न हि शक्यते अनुष्ठातुम्। अग्निशोमी हिंसां त्यक्त्वा ज्योतिष्टोमः कर्तुं न शक्यते, तर्हि ज्योतिष्टोमः क्रियते इत्युक्तौ हिंसा क्रियते इत्यर्थः। हिंसा न कर्तव्या इति शास्त्रमस्ति, अनयोर्विरोधः अस्ति। पूर्वं भवता किम् उक्तम्? अंगं कृत्वर्थं निषेधः पुरुषार्थः इति अनयोर्विरोधः नास्ति। निषेधः पुरुषार्थः नाम निषिध्यमानं यदि भवान् करोति तर्हि पापं भवति। निषेध पुरुषार्थः इत्यस्य कोऽर्थः? निषिध्यमानं भवान् करोति चेत् पापं भवति इत्यर्थः। पापमपि भवतु, कृत्वर्थम् अङ्गमपि अनुष्ठीयताम् इति सांख्येन उक्तम्। इदानीं किम् उच्यते? सांगज्योतिष्टोमः पुरुषार्थः। सांगज्योतिष्टोमः पुरुषस्य पुण्याय भवति। तस्य पुरुषस्य पापं भवति इति प्रतिषेधः भवति चेत् कथं तेन कर्तुं शक्यते? कृत्वा परिहारार्थं प्रायश्चित्तम् आचरति। नहीं, पापं नाम ज्योतिष्टोमेनैव पापं भवति चेत् किं करोति? अतएव अंगविधिमात्र पर्यालोचनायाम् इत्युक्तम्। अंगविधिमात्र पर्यालोचनायाम् अंगं क्रियते, पुरुषस्य पापं भवति, यागः सद्गुणः भवति। तदानीं क्लेशः नास्ति पूर्वपक्षे। इदानीं किं भवति? यागः एव पुरुषार्थः इति पक्षः स्वीक्रियते चेत्, यागः एव हिंसायुक्तः इति स्वीक्रियते चेत्, यागः तत्र पापजनकः भवति, यागः तत्र असद्गुणः भवति, विगुणः भवति इत्येव आयाति किल। विगुणः भवति इति कथं सिद्ध्यति आचार्य? हिंसया साद्गुण्यमपि सिद्धं, पापमपि उत्पन्नं कृत्वा? तथा नास्ति। हिंसया सहितः यागः, पूर्वं किम् उक्तं? हिंसा तावत् निषेधविषयः, हिंसया तावत् यागस्य साद्गुण्यं भवति इति उक्तं पूर्वपक्षिणा। अस्माभिः तथा नोच्यते। हिंसा तावत् प्रतिषेधविषया भवति। हिंसा यद्यपि अंगमेव, तथापि हिंसायुक्तः ज्योतिष्टोमः वर्तते किल। ज्योतिष्टोमः अपि इदानीं विगुणः जातः। अच्छा, अंगविषये तु वैगुण्यं न सम्पादितं हिंसा, इदानीं याग प्रधानविषये तु वैगुण्यं सम्पादयति इति किमर्थम् उच्यते आचार्य? तत्र यथा साद्गुण्यं सम्पादयति, पापमपि सम्पादयति, परिहारार्थं प्रायश्चित्तम् आचिनोति। तत्र किं विषयः अयम् अस्ति? अंगविषये साद्गुण्यं सम्पादयति इति पूर्वपक्षिणा उक्तं। सिद्धान्ति किं वदति?
अंगविधिमात्र पर्यालोचनं नास्ति इति वदति। आम्। ज्योतिष्ठोमेन यजेत स्वर्गकामः सोमेन यजेत इति वाक्यमस्ति। अनेन वाक्येन अंगसहित ज्योतिष्ठोमः कर्तव्यः इति आयाति। अंगं यदि निषेध विषयः भवति, अंगं हिंसा निषेध शास्त्र विषयः यदा भवति तदानीं सांग ज्योतिष्ठोमः निषिद्धो जातः किल। सांग ज्योतिष्ठोमः किल विधीयते, प्रधानमात्रं न विधीयते किल। प्रधानमात्रं विधीयते वा न वा? न। सांग ज्योतिष्ठोमः विधीयते। अंगे अंगं तावत् निषेध विषयः भवति चेत् अंगसहित ज्योतिष्ठोमः निषिद्धो भवति। इदानीम् अंगसहित ज्योतिष्ठोमः निषिद्धो भवति। विशेषणस्य अंगस्य निषिद्धत्वात् अंगसहित ज्योतिष्ठोमः निषिद्धो भवति। अवगतं वा? अंगसहित ज्योतिष्ठोमः निषिद्धो भवति, तदानीं विरोधः भवति। विरोधे सति विहितेतर विषयकत्वं निषेधशास्त्रस्य वक्तव्यम्। इदानीं स्पष्टं जातं वा? पंक्तिं पुनः पश्यतु। ज्योतिष्ठोम विधिस्तु सांगं प्रधानं पुरुषस्य विदधत् पुरुषार्थ हिंसा निषेधम अग्निशोमीय हिंसायाम् अवतरन्तं निरुणद्धि। पुरुषार्थ हिंसा निषेधम अग्निशोमीय हिंसायाम् अवतरन्तं निरुणद्धि। विधि किं करोति? ज्योतिष्ठोम विधिस्तु सांगं प्रधानं पुरुषस्य विदधाति। पुरुषार्थ हिंसा निषेधः अग्निशोमीय हिंसायां प्रवृत्तः। अग्निशोमीय हिंसा न कर्तव्या, अग्निशोमीय हिंसा न कर्तव्या इत्यपि आयाति किल। तदानीं निरुणद्धि। ज्योतिष्ठोम विधिस्तु सांगं प्रधानं सिद्धान्तं वदति। ज्योतिष्ठोम विधिः सांगं प्रधानं पुरुषस्य विदधत्। अत्र हिंसा सामान्ये निषेधः प्रवर्तते। अयं निषेधः अग्निशोमी हिंसायामपि अवतरति। इदं विधिवाक्यं तं निषेधं निरुणद्धि। अत्र भवतः कार्यं नास्ति, अन्यत्र कार्यम् अस्ति इति वदति। अन्यत्र कार्यम् अस्ति इति वदति। कः अभिप्रायः? सांगं प्रधानं विदधत्। यदि अंगमात्रं विदधाति इति मन्यता, अंगमात्रं केनचित् वाक्येन विधीयते इति मन्यता, अंगं कृत्वर्थं भवति, इदं पुरुषार्थं भवति इति वक्तुं शक्यते। ज्योतिष्ठोम वाक्यं तावत् ज्योतिष्ठोमस्य विधायकं वाक्यं। ज्योतिष्ठोम शास्त्रं तु अनुष्ठातव्यमे। ज्योतिष्ठोम शास्त्रस्य अनुष्ठानं कर्तव्यमेव वर्तते। अनुष्ठानं कर्तव्यं चेत् अंगानुष्ठानं कर्तव्यमेव वर्तते। सांगज्योतिष्ठोमानुष्ठानमेव कर्तव्यम्। सांगज्योतिष्ठोमानुष्ठानं कर्तव्यं चेत् मध्ये सर्वहिंसा विषयक निषेधशास्त्रम् आगच्छति चेत् तं दूरीकरोति। तं निषेधं दूरीकरोति इति एवं किल। अतः विधेः ज्योतिष्ठोम विधेः सार्थक्यार्थं विहितेतर विषयकत्वं वक्तव्यमेव। अन्यथा ज्योतिष्ठोम विधि व्यर्थः स्यात्। ज्योतिष्ठोम विधि अन्यथा व्यर्थः स्यात्। अवगतं वा? अन्यथा ज्योतिष्ठोम विधि व्यर्थः स्यात्। विधौ तु अप्रवर्तके सति अग्निशोमीय हिंसापि प्रतिषिध्येत एवं जातं। किमर्थं च एतावत् पर्यन्तं तन्मतं निरस्तं सांख्यमतं। तत्र सारभूतः विषय अयमेव वर्तते। सांगज्योतिष्ठोम विधिः पुरुषार्थः भवति। मया प्रथमतः एव उक्तमस्ति, अंगविधिः कृत्वर्थः इति वक्तुं शक्यते। सांगज्योतिष्ठोम विधिस्तु पुरुषार्थः सः विधिः। न हिंस्यात् सर्वा भूतानि इति निषेधस्तावत् पुरुषार्थः। अनयोर्विरोधः भवति। अनयोर्विरोधः कदा भवति? सांगज्योतिष्ठोम अनुष्ठानार्थं यदा अग्निशोमी हिंसां करोति अयं पुरुषः, तत्रापि हिंसा निषेधः यदि प्रवर्तते तदानीं विरोधः भवति।
तदानीं विरोधः भवति। ज्ञातं वा? इतः परं किमर्थञ्च शेनस्य विधेयत्वं निराक्रियते? शेनस्य विधेयत्वं किमर्थं निराक्रियते? प्रतिषेधसिद्ध्यर्थम् इति चेत् कः प्रतिषेधः? तत्र वदति शेनस्य विधेयत्वं निराकर्तव्यम् इति प्राभाकरः उक्तवान्। तत्र वदति शेनस्य विधेयत्वं किमर्थम् अस्माभिः निराकर्तव्यं? किमर्थं निराकर्तव्यं चेत् न हिंस्या प्रतिषेधसिद्ध्यर्थं प्रतिषेधस्य सिद्ध्यर्थं प्रतिषेधः कः? न हिंस्यात् सर्वा भूतानि इति। तत्र वदति न हिंस्यात् सर्वा भूतानि इति प्रतिषेधस्तु हिंसा विषयकः। शेने कथं सः निषेधः प्रवर्तते? शेनस्तु न हिंसा, शेन फलञ्च हिंसा न शेनः, शेन यागस्तु न हिंसा, शेन फलं हिंसा। तथा चोक्तं यो हिंसितुम् इच्छेत् तस्यायम् अभ्युपायः इति हि तेषाम् उपदेशः। भाष्यं यः हिंसितुम् इच्छेत् तस्य अयम् अभ्युपायः इति हि तेषाम् उपदेशः। अवगम्यते वा इति कश्चित् वाह। अन्यः वदति शेनस्य कर्तव्यत्वे सति बलात् फलमपि हिंसा कर्तव्या भवति इति न निषेद्धुं शक्यते। कश्चन वदति शेनः कर्तव्यः, तत्फलं हिंसा न कर्तव्या इति भवता उच्यते। शेनः कर्तव्यश्चेत् तत्फलं हिंसापि कर्तव्या एव भवितुमर्हति। अतः फलस्य कर्तव्यता निरासार्थं शेनस्य कर्तव्यता निरस्यते इति। तदिदम् असम्बद्धं यथैव हि शेनापूर्वस्य कर्तव्यतायां सत्यामपि तत्साध्य फलस्य कर्तव्यता न प्रसज्यते, तथा यागस्य कर्तव्यत्वे सत्यपि रागप्राप्तस्य फलस्य नास्ति कर्तव्यता भवति। तस्मात् अनर्थकं शेन कर्तव्यता निराकरणं, तस्मात् हिंसैवात्र प्रत्युदाहरणं। तत्र वदति यथा शेन अपूर्वं कर्तव्यम् इति चेदपि फलस्य कर्तव्यता नास्ति भवन्मते। अपूर्वं कर्तव्यम् इति वदतां प्राभाकराणां मते अपूर्वं किल कार्यम् इत्युच्यते। अपूर्वस्य कार्यत्वेपि अपूर्वकार्यस्य स्वर्गादेः कार्यत्वं नास्ति तेषां मते। तद्वत् यागः कर्तव्यः भवति चेदपि रागप्राप्तं फलं, हिंसारूपं फलं, शत्रुवधरूपं फलं न कर्तव्यं भविष्यति। तस्मात् अनर्थकं शेन कर्तव्यता निराकरणं। प्राभाकरैः शेनस्य कर्तव्यता निराक्रियते इति यदुक्तं तद् अयुक्तम्, अनावश्यकं। तत् हिंसैव अत्र प्रत्युदाहरणम्। अत्र शेन प्रत्युदाहरणं शेनजन्य हिंसा न शेनः, हिंसैवात्र प्रत्युदाहरणम् इति। तत्र इदञ्च अपरम् एकदेशिनः प्रश्नः अर्थशब्देन किम् उच्यते? चोर्थो धर्मः इत्यत्र अर्थशब्देन श्रेयस्साधनम् उच्यते चेत् नित्यानां श्रेयस्साधनत्वं नास्ति। नित्यानां तावत् तेषां मते फलं किमपि नास्ति। न तथा नोच्यते मया। यत् निषिद्धफलं न भवति तत् अर्थशब्देन उच्यते। अर्थत्वं नाम न श्रेयस्साधनत्वं किन्तु निषिद्धफलकत्वाभावः इति यदि उच्यते तथा सति तर्हि नन्यर्थविषयस्य अपूर्वस्य धर्मत्वप्रसङ्गः यत्र निषेधः क्रियते, यद् नन्यर्थविषयस्य यद् निषिद्धफलं न भवति तत् अर्थशब्देन उच्यते इति भवता उच्यते किल। नन्यर्थविषयस्य इत्युक्तं। नन्यर्थविषयो नाम नकलञ्जं भक्षयेत् इत्यत्र अपूर्वमेव उच्यते तेषां पक्षे। कलञ्जभक्षण निवृत्ति जन्यम् अपूर्वं तत्र उच्यते। कलञ्जभक्षण निवृत्ति जन्यम् अपूर्वम् इति प्राभाकरमते उच्यते। तस्य अपूर्वस्य धर्मत्व प्रसङ्गः चोदनालक्षणत्वम् अस्ति भवन्मतरीत्या। नकलञ्जं भक्षयेत् इति चोदनालक्षणत्वं चोदनाप्रमाणकत्वम् अस्ति। निषिद्धफलकत्वमपि नास्ति तस्य। कलञ्जभक्षणस्य निषिद्धफलकत्वम् अस्ति, कलञ्जभक्षण निवृत्तिजन्य अपूर्वस्य निषिद्धफलकत्वं नास्ति। भवतु इति चेत् न लोकविरोधात्
तत्र अपूर्वस्य धर्मत्वं केनापि नोच्यते। यत् निषिद्धफलं न भवति, यत् निषिद्धफलकं न भवति इति अस्य अन्योपि अर्थः वक्तुं शक्यते। स्वर्गकामो यजेत इत्यत्रापि अपूर्वस्य धर्मत्वापत्तिः। एतेषां मते अपूर्वं न धर्मः, यागादिरेव धर्मः इति एते वदन्ति। लोके यागादिकं कुर्वन्तः जनाः एव धार्मिकाः इति उच्यते। यो हि हिंसायाम् उद्युक्तः प्रतिषेधवशात् निवर्तते न तं धार्मिक इत्याचक्षते, किन्तु अधर्मान् निवृत्त इत्येतावत्। हिंसायाम् उद्युक्तः प्रतिषेधवशात् निवृत्तः तं जनाः धार्मिकः इति न वदन्ति, अधर्मात् निवृत्तः इत्येव वदन्ति। अतः कलञ्जभक्षण निवृत्तिजन्यं यत् अपूर्वं तस्य अपूर्वस्य धर्मत्वं नस्य धर्मत्वापत्तिः इति आपत्तिः तिष्ठत्येव। तदाहुः लोकसिद्धस्य लक्षणं परीक्षकैः वक्तव्यं। तत्र लोके यद् सिद्धम् अस्ति तत् लक्षणं। लोके सिद्धाः ये पदार्थाः, यथा सिद्धाः पदार्थाः तथा पदार्थान् स्वीकृत्य लक्षणं वक्तव्यं। न वृद्ध्यादिवत् परिभाषणं। वृद्धिरादैच इत्युक्तं परिभाषा। आदैच वृद्धि संज्ञा स्यात् इति पाणिनिः उक्तवान्। सा परिभाषा लोके न प्रवर्तते। तत्र आ एव आदैच ऐ औ एते शब्दाः वृद्धि आदैच वृद्धि संज्ञा स्यात् इति तत् परिभाषा। लोके तावत् वृद्धि इति शब्दस्य अन्य अर्थः वर्तते। अतः इति चोदनासूत्रम्। अनन्तरं तस्य निमित्तपरिष्टिः। अनेन सूत्रेण चोदनाख्यस्य निमित्तस्य परीक्षणम् अस्मिन् पादे वक्ष्यमाणम् अथात शेषलक्षणम् अथ विशेषलक्षणम् इतिवत् सुखग्रहणार्थम् अनुकीर्त्यते। चोदनाख्यं यत् निमित्तं प्रमाणं तस्य परीक्षणम् अस्मिन् पादे करिष्यते। अथात शेषलक्षणम् इति तृतीयाध्याये उक्तम्। अथ विशेषलक्षणम् इति तत्र अतिदेशाध्याये उक्तं। विशेषातिदेशः तद्वत् सुखग्रहणार्थम् उच्यते। प्रतिज्ञा क्रियते। चोदनैव इत्यस्य अर्थस्य साधनाय प्रत्यक्षादीनाम् अनिमित्तत्वम् उच्यते। अनन्तरसूत्रे चोदनैव प्रमाणम्, अन्यत् प्रमाणं नास्ति, प्रत्यक्षादिकम् अनिमित्तम् अप्रमाणम् इति अनन्तरम् अत्र उच्यते तत्संप्रयोगे इति। अस्य परीष्टिः इत्यस्ति किल, परीष्टिर्नाम परीक्षा। इषु गतौ इति धातोः तत्र इच्छार्थः इषु गतौ इति धातुः युच् प्रत्ययः भवति चेत् तत्र तिन् विकल्पेन भवति। तत्र युज् विधौ पर्येषणा इति रूपं, तिन् विधौ परीष्टिः इति रूपं। तद् इषु गतौ इति धातुः इच्छार्थकः धातुः, तदुपरि युच् विहितः। तत्र परेर्वा इति सूत्रेण विकल्पेन तिन् युचोः विधानं। तिन् भवति चेत् परीष्टिः इति रूपं, परीक्षा इत्यर्थः। श्वः पश्यामः।